णपत नम वरवर सर्वजनमेजमा स्वा ओम ऐसी नम शिपशक्त रूपिण्य न ओं नम शिवयू ओं ओं श्रीगुरभ्यो नमिचर्ल वेणुगोपालेय नमूं नमः ओम हयग्रीवय नम हय्रीवस्तोत्र

अनैश्रय्यंतरुबिहित हताशेषा व्यम हय वनमी महिम साम्रा प्रतिपदमृचा धाम यदुषा लय प्रचुारा लहरी वितति गोधजलधे अथा दर्पुभ्यकुलकोलाहल भव क्वंत नेशाची संचिता प्रजा दृष्टि रंजन धीर श्रीरपूर्वा वक्त्रीवेदं भातु मे वादिवक्त्रा वायीशाख्या वासुदेवस्य मूर्तिः विशुद्धविज्ञानगणस्वरूपं विज्ञानविश्रणनभद्रदीक्षं दयानिधिं देहभृतं शरण्यं देवं भयग्रीवमहं प्रपद्ये अपौरुषेयैरपि वा प्रपञ्चै अद्यापि ते भूतिमदृष्टपारां सुवर्णसं मुग्धयिति त्वयैव कारुण्यतो नाथकटार्क्षणीयः दार्क्षण्यरम्यानिर्सस्यमूर्तिः देवी सरोजातनधर्मपत्नी व्यासादयोऽपि व्यपदेश्यवाचः

देव त्रिदे त्रिदेशरिति त्रिदेशेश्वराणाम् अस्पृष्टढोलायितमाधिराज्यम् अग्नौ समे दाक्षिषि आतस्तिवान्मन्त्रमयं शरीरम् आतष्टिवान्मन्त्रमयं शरीरम् अखण्डसारैर्हमिषां आप्यायनं यो व्योम विदच्छे यन्मूलमी दृक्प्रतिदृक्प्रतिभान्मूलमी दृक्प्रतिभातत्वं प्रतिभातत्वं जामूलमां नाय मम महातृमाणं तत्त्वेन जानन्ति विशुद्धसत्त्वात्त्वामक्षरामक्षर मातृकां त्वाम् अव्याकृताव्याकृतवानसि त्वं नामानि रूपाणि च यानि पूर्वं शंसन्ति तेषां चरमां प्रतिष्ठां वायीश्वर त्वां त्वदुपज्ञवाचः मुग्धेन्द्वनिष्यन्दविलोभनीयां मूर्तिं तवानन्दसुधाप्रसूतिम्

आप्लावयन्तं विशदैर्मयूकैः वाचां प्रवाहैरनिवारितैस्ते मन्दाकिनि मन्दयितुं क्षमन्ते स्वामिन्भवध्यानसुधाभिषेकात् वहन्ति धान्याकुलकानुबन्धम् अलक्षिते क्वापि निरूढमूलम् अङ्गेशिवानं रसु ्रतीचा हृदयेन धन्या स्वध्यानचन्द्रोदय वर्धमानम् अमान्तमानन्दमयुपयोधिमन्तः पयोभिरक्ष्णाम् पयो परिवाहयन्ति तैरानुभावा सदि सदीनभावाः अमृदवीर्या तदनुग्रहेण विपश्चितो नागतरन्ति तरन्ति मायाम् वैहारिकी मोहन पिंचिकांते कांते प्राज्ञर्मितानां तपसां विपाता प्रत्यग्रनिष्ठेनि श्रेयस संपदो मे समेधिशीरं सवपाद पद्मे संकल्प चिंता सुरेन्द्रचूडापदलालितानां त्वदङ्ग्रिरजीवरजकणानां भूयान् प्रसादो मयिनाथ भूयात् परेस्पुरन् नूपुरचित्रभानुप्रकाशनिर्धोतमोऽनुषङ्गजद्वयीं ते परिचिन्मयेन्तः प्रभोदरजीवविभातसन्ध्याम् तत् किङ्करालङ्करणोचितानां तयैव कल्पान्तरपालितानां मन्सुप्रणादं मणिनूपुरन्ते मञ्जूषिकां वेदगिरां प्रतीमः सञ्चिन्तयामि प्रतिभातशास्तान् सन्धुक्षयन्तं सभयप्रदीपम् विज्ञानकल्पद्रुमपल्लवाभं व्याज्ञानमुद्रा मधुरं करन्ते चित्ते करो मे सव्येतरं नाथकरं त्वदीयं ज्ञानामृतोदञ्चनलपानलपुलं पटानाम् लीलाघटीयन्त्रमिवाश्रितानां प्रबोधसिन्धोरयिप्रकाशै प्रवालसङ्घातमिवोद्वहन्तं विभावये देवस पुस्तकन्ते वामङ्करं दक्षिणमाश्रितानां तमांसि वित्त्वा विषदैमयूकैतं प्रीडयन्तं विदुषश्च कोरान् दिशामये त्वं नवपुण्डरीके शरद्गणे चन्द्रमिव स्फुरन्तं दिशन्तु मे देव सदा त्वदीया दे दयातरङ्गानुचरकटाचारोत्रेषु पुंसाममृतं शरन्तीं सरस्वतीं संश्रितकामधेनुं विशेषवित्पारिषदेषु नाधा

बद्धसूरः नानाविधानामगतिः कलानां न चापि दीर्घेषु कृतावतारः ध्रुवन्तवानादपरिग्रहायाह्नवं नवं पात्रमहं दयाः अकम्पनीयान्यपनीतिवेदैरलङ्कृषीरङ् हृदयं मदीयम् शंका कलङ्का पगमो द्वलानि तत्वाने रम्यन्ति तव प्रसादं याध्या मुद्रं कर सरसि दै पुस्तकं शंकचक्रे वेब्राद देव न पाटी का अम्लान श्री अमृत सुभिप्लावयन्मा आविभूया नरह महिमा मान सेवागदीसह वागत सिद्धि हेतु तो पदतय ग्रीवसंसुतेम भक्तय कविार्तिक geodesic शरणां एंगडनाधिने विरतितामेता इति यग्रेव स्तोत्रं सम्पूर्णं लोका समस्ता दुखिनो भवन्तु लोका समस्ता दुखिनो भवन्तु लोका समस्ता दुखिनो शान्ते शान्ते शान्तिः स्वस्ति